नमः। पत्राचारद्वारा संस्कृतम् इति पाठ्यक्रमस्य प्रवेशः इति पुस्तकस्य अनुशिक्षणे स्वागतम्। अधुना द्वितीयं पाठं पठामः। अस्मिन् अनुशिक्षणे वयम् युष्मद् अस्मद् इति सर्वनामशब्दप्रयोगं पठामः। चित्रं सावधानं पश्यन्तु। चित्रे शिक्षकः अस्ति। सः किं वदति? सः वदति अहं शिक्षकः। अत्र छात्रः अस्ति। शिक्षकः वदति त्वं छात्रः। एवं बालिका वदति अहं बालिका। बालिका शिक्षिकां वदति त्वं शिक्षिका। अत्र अन्यानि उदाहरणानि सन्ति। पश्यन्तु। अहं चालकः, अहं गायकः, त्वं सौचिकः, त्वं कृषकः। अधुना आवां युवाम् इति पदद्वयस्य प्रयोगं पठामः। सावधानं पश्यन्तु। आवां युवकौ, युवां बालकौ, एवं आवां बालिके, युवां शिक्षिके। अहम् इत्यस्य द्विवचनम् अस्ति आवां, त्वम् इत्यस्य द्विवचनम् अस्ति युवाम्। अत्र अन्य उदाहरणानि सन्ति। पश्यन्तु। आवां चालकौ, आवां गायकौ, युवां सौचिकौ, युवां कृषकौ। अधुना वयं यूयम् इति पदद्वयस्य प्रयोगं पठामः। सावधानं पश्यन्तु। वयं युवकाः, यूयं बालकाः, एवं वयं बालिकाः, यूयं शिक्षिकाः। अहम् इत्यस्य बहुवचनम् अस्ति वयम्, त्वम् इत्यस्य बहुवचनम् अस्ति यूयम्। अत्र अन्य उदाहरणानि सन्ति। पश्यन्तु। वयं चालकाः, वयं गायकाः, यूयं सौचिकाः, यूयं कृषकाः। अस्मद् शब्दस्य प्रथमाविभक्तिरूपाणि सन्ति अहम्, आवां, वयम् इति। एकवचने अहम्, द्विवचने आवां, बहुवचने वयम् इति। युष्मद् शब्दस्य प्रथमाविभक्तिरूपाणि सन्ति त्वं, युवां, यूयम् इति। एकवचने त्वं, द्विवचने युवां, बहुवचने यूयम्। अत्र अहम्, आवां, वयम् इति उत्तमपुरुषस्य कर्तृपदानि सन्ति। त्वं, युवां, यूयम् इति मध्यमपुरुषस्य कर्तृपदानि सन्ति। इदानीम् एतेषां क्रियापदेन सह प्रयोगं पश्यामः। प्रथमम् अहम्, आवां, वयम्। एतेषां प्रयोगं पश्यामः। अहं छात्रः अस्मि। अहं पठामि। अहं लिखामि। अहं क्रीडामि। आवां छात्रौ स्वः। आवां पठावः। आवां लिखावः। आवां क्रीडावः। वयं छात्राः स्मः। वयं पठामः। वयं लिखामः। वयं क्रीडामः। अहम् इत्यस्य प्रयोगसमये क्रियापदस्य अन्ते आमि इति श्रूयते। यथा अहं पठामि, अहं लिखामि, अहं क्रीडामि। आवाम् इत्यस्य प्रयोगसमये क्रियापदस्य अन्ते आवः इति श्रूयते। यथा आवां पठावः, आवां लिखावः, आवां क्रीडावः।
वयम् इत्यस्य प्रयोगसमये क्रियापदस्य अन्ते आमः इति श्रूयते। यथा वयं पठामः, वयं लिखामः, वयं क्रीडामः इति। उत्तमपुरुषे अहम्, आवां, वयम् इत्येव कर्तृपदानि भवन्ति। अधुना मध्यमपुरुषस्य कर्तृपदानां त्वं, युवां, यूयम् इति एतेषां प्रयोगं पश्यामः। यथा त्वं छात्रः असि, त्वं पठसि, त्वं लिखसि, त्वं क्रीडसि इति। युवां छात्रौ स्तः, युवां पठतः, युवां लिखतः, युवां क्रीडतः। यूयं छात्राः स्त, यूयं पठत, यूयं लिखत, यूयं क्रीडथ। यदा त्वम् इत्यस्य प्रयोगः भवति तदा क्रियापदस्य अन्ते सि इति श्रूयते। यथा त्वं पठसि, त्वं लिखसि, त्वं क्रीडसि इति। यदा युवाम् इति पदस्य वाक्येषु प्रयोगः भवति तदा क्रियापदानाम् अन्ते थः इति ध्वनिः श्रूयते। यथा युवां पठथः, युवां लिखथः, युवां क्रीडथः इति। यूयम् इति बहुवचनस्य कर्तृपदस्य प्रयोगसमये क्रियापदानाम् अन्ते थ इति ध्वनिः श्रूयते। यथा यूयं पठथ, यूयं लिखथ, यूयं क्रीडथ इति। मध्यमपुरुषे त्वं, युवां, यूयम् इति एतानि एव कर्तृपदानि भवन्ति। पुल्लिङ्गे बालकस्य कृते त्वं पठसि, अहं पठामि इति वाक्यं भवति। स्त्रीलिङ्गे बालिकायाः कृते अपि त्वं पठसि, अहं पठामि इति वाक्यं भवति। नपुंसकलिङ्गेऽपि पत्रस्य कृते त्वं पतति, अहं पतामि इति वाक्यं भवति। अर्थात् युष्मद् अस्मद् शब्दयोः लिङ्गानुसारं रूपभेदः न भवति। अतः एते शब्दाः त्रिलिङ्गकशब्दाः भवन्ति। अधुना अभ्यासाय अन्यानि वाक्यानि पश्यामः। त्वं पठसि, त्वं नमसि, त्वं वदसि, त्वं पश्यसि, त्वं पृच्छसि, त्वं गच्छसि, त्वं धावसि, त्वं अटसि, त्वं तिष्ठसि, त्वं क्रीडसि। एतानि मध्यमपुरुषस्य एकवचनस्य वाक्यानि सन्ति। मध्यमपुरुषस्य एकवचनस्य कर्ता त्वम् इति भवति। अन्यानि वाक्यानि सन्ति यूयं खादथ, यूयं हसथ, यूयं गायथ, यूयं लिखथ, यूयं वहथ, यूयं पिबथ, यूयं पतथ, यूयं यच्छथ। अत्र क्रियापदं बहुवचने अस्ति। मध्यमपुरुषस्य बहुवचने यूयम् इति कर्तृपदं भवति। अग्रे वाक्यानि सन्ति अहम् इच्छामि, अहं नृत्यामि, अहं स्मरामि, अहं जिघ्रामि, अहं वसामि, अहं वदामि, अहं गच्छामि, अहं धावामि, अहं पृच्छामि, अहं पश्यामि। अत्र अहम् इति उत्तमपुरुषस्य एकवचनकर्तृपदम् अस्ति। क्रियापदेषु अन्ते आमि इति ध्वनिः श्रूयते।
अन्यवाक्यानि सन्ति वयं क्रीडामः, वयं लिखामः, वयं पिबामः, वयं यच्छामः, वयं तिष्ठामः, वयं नमामः, वयं वहामः, वयं नयामः, वयं धावामः, वयं स्मरामः इति। एतानि वाक्यानि वर्तमानकाले सन्ति, उत्तमपुरुषे सन्ति, बहुवचने सन्ति। उत्तमपुरुषस्य बहुवचने सर्वदा वयम् इति कर्तृपदम् आगच्छति। एवं सर्वेषां क्रियापदानां त्रयः पुरुषाः भवन्ति: प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः। त्रीणि वचनानि च भवन्ति: एकवचनं, द्विवचनं, बहुवचनम् इति। यथा पठ इति धातोः पठति, पठतः, पठन्ति इति प्रथमपुरुषे, पठसि, पठतः, पठता इति मध्यमपुरुषे, पठामि, पठावः, पठामः इति उत्तमपुरुषे रूपाणि भवन्ति। तथैव लिख् धातोः लिखति, लिखतः, लिखन्ति, लिखसि, लिखथः, लिखथा, लिखामि, लिखावः, लिखामः। क्रीड् धातोः क्रीडति, क्रीडतः, क्रीडन्ति, क्रीडसि, क्रीडथः, क्रीडथा, क्रीडामि, क्रीडावः, क्रीडामः इति रूपाणि भवन्ति। एवमेव अन्येषां धातूनां रूपाणि भवन्ति। एवम् अस्मिन् अभ्यासे अस्माभिः पठितं यत् क्रियायाः त्रयः पुरुषाः भवन्ति: प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः। त्रीणि वचनानि भवन्ति: एकवचनं, द्विवचनं, बहुवचनं। प्रथमपुरुषस्य क्रियापदानाम् अन्ते एकवचने ति, द्विवचने तः, बहुवचने अन्ति इति ध्वनिः श्रूयते। मध्यमपुरुषस्य क्रियापदानाम् अन्ते एकवचने सि, द्विवचने थः, बहुवचने थ इति ध्वनिः श्रूयते। उत्तमपुरुषस्य एकवचने आमि, द्विवचने आवः, बहुवचने आमः इति ध्वनिः श्रूयते। मध्यमपुरुषस्य कर्तृपदानि त्वं, युवां, यूयम् इति भवन्ति। उत्तमपुरुषस्य कर्तृपदानि अहम्, आवां, वयम् इति भवन्ति। युष्मद् अस्मद् शब्दौ विहाय अन्यानि कर्तृपदानि प्रथमपुरुषे भवन्ति। युष्मद् अस्मद् शब्दयोः त्रिषु लिङ्गेषु समानरूपाणि भवन्ति इति। एतावता वयं युष्मद् अस्मद् इति सर्वनामशब्दानां वाक्यप्रयोगं पठितवन्तः। अनेन सह द्वितीयपाठः समाप्तः। अग्रिमपाठे पुनः मिलामः। धन्यवादः।